ॐ श्रीनृसिंहकवचं। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव सर्वमोक्षप्रदायकं। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितम् उरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता स विनयं स्तूयमानमुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः। सर्वगोपिस्तम्भवासः फालं मे रक्षतु ध्वनिं। नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः। स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः। नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः। सर्वविद्याधिपः पातु नृसिंहो रसनां मम। वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत्। दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ। करौ मे देववरदो नृसिंहः पातु सर्वतः। हृदयं योगिसाध्यश्च निवासं पातु मे हरिः। मध्यं पातु हिरण्याक्षवक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिस्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। ऊरू मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभारहर्ता योऽसौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुं। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैरृतौ। पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः। नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसाराभयदः पातु मृत्योर्मृत्युर्नृकेसरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं। भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं नृसिंहकवचम्।